आर्तिक्यं समर्पयामि जरोदसीकृतमात्मादिवन्दनं देवादिवन्दनं मन्त्रादिवन्दनं मन्त्रपुष्पाञ्जलि हरे राम जगने नजगनमयजन्त देवास्तानि धर्माणि प्रतमान्या सत्नाते हनाकं महिमानः सचक्रेत्र पूर्वे साध्याः सन्ति देवाः हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ गणाम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सुरथ सुमंगल सुमन लिए भोले भक्त खड़े तेरे द्वार पुष्पांजलि अर्पण करो भोलेनाथ करो स्वीकार।